मन्यवभूतोऽथगिशवे नमः नमस्ते अस्तु धन्वदे बाहुभ्यामुदते नमः या तैषु शिवतमाशिवम् बभूव ते तनुः शिवा शरव्याय तवतया नो रुद्रम् मृडया या ते रुद्र शिवा तनूरघोर अपापकाशिनी तया नस्तनुभाषन्तवया कीर्त्यन्तापि चागशीः या विशुङ्गिच्छन्तकस्ते विभर्षस्तवे शिवाम् गिरिप्रतम् गुरुमाहि पुंसि श्रियेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमिज्जन्त यक्ष्मम् सुमना असत् अभ्यवोचदति दैव्योऽभिषक् अहीगुस्य सन्माम् जम्बयत् सन्माश्चयातु धान्यः असौ यस्त्राम्रो अरुणमुदबभ्रुः मङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्षु श्रुता सकस्रुतो वैश् गुङ्गीड ईमहे असभ्योपधिनीलग्रीवो विलोकितः उदैनम् गोप अदुसन्नदुसन्नुदघार्यः उदैनम् विश्वाभूतानि सदुष्टो मुडयातिरः नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीतुते असभ्यो हस्ते तेभ्यो करम् नमः क्रमुञ्च तन्मनस्त्वमुयोरार्तियोर्ज्या यास्ते हस्तकित्ता भगवो वप तत्यनुस्वगुं सहस्राच सदेषु ते निशीर्य शल्यानाकाशिवो न सुमना भव विज्जम् ननुक्कवर्तिनो विशल्यो मानवागुम्भुता अनेसन्नस्ये च महापुरस्य निशङ्गरिः या ते येतिर्मीडुष्टमहस्ते बभूव ते ननुः तयास्मान् विश्वहस्त्वमयक्ष्वया परिभुजा नमस्ते अश्वायुधाय आततादुग्धवे उमाभ्यामुदते नमो बाहुभ्याम् तव तन्मने परिते तन्मनो मेतिरस्मान् वृणक्तु विश्वतः अतो विसुतिस्तवारे अस्मिन्निदे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय धर्मेश्वराय सदाशिवाय श्रीमन्महादेवाय